वन्दे नवघनश्यामं पीतकौशेयवाससं सानन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं राधेशं राधिकाप्राणवल्लभं वल्लवीसु राधासेवितपादाब्जं राधावक्षस्थलस्थितं राधा राधानुगम् राधिकेशं राधानुकृतमानसं राधाधारं भवाधारं सर्वाधारं नमामितं राधाकृत्पद्ममध्ये च वसन्तं सन्ततं शुभं राधासहरं शश्वराधा ध्यायन्ते योगिनो योगात् सिद्धसिद्धेश्वराश्चयं तं शुद्धं भगवन्तं सनातनं सेवन्दे सददं सन्तो ब्रह्मेशाशेषसंज्ञगा सेवन्दे निर्गुणं ब्रह्म भगवन्तं सनातनं निर्लिप्तं च निरीहं च परमानन्दमीश्वरम् नित्यं सत्यं च परमं भगवन्तं सनातनं यं स्रष्टराधिभूतं च सर्वबीजं परात्परं योगिनस्तं प्रब्यन्ते भगवन्तं सनातनं बीजं नानावताराणां सर्वकारणकारणम् वेदा वेद्यं वेदबीजं वेदकारणकारणम्